ॐ सर्वमङ्गलमाङ्गल्ये शिवे ते शरण्ये त्र्यम्बगे गौरि श्री अभिरामि नमोऽ नमस्ते ललिते दे देवी श्रीमत्सिंहासनेश्वरि भक्तानाम् दे इष्ट मातः श्री अभिरामि नमोऽसुदे चन्द्रोदयम् घृतवति डङ्गेण महेश्वरि आयुर्देहि जगन्मातः श्री अभिरामि नमोऽस्तुदे सुधुधा गणेश श्रीकान्ते चरनागधवत्सले आरोग्यम् देहि मे नित्यम् श्री अभिरामि नमोऽस्तु सुदे कल्याणी मङ्गलम् देहि जगन्मङ्गलकारिणी ऐश्वर्यम् मे नित्यम् श्री अभिरामि नमोऽस्तुदे चन्द्रमण्डलमध्यस्थे महातृपुर सुन्दरि श्रीचक्रराज निलये श्री, श्री अभिरामि नमोऽ सुदे आजीवलोचने पूर्णे पूर्ण चन्द्र विधायिनी सौभाग्यम् देहि मे नित्यम् श्री अभिरामि नमोऽस्तुदे गणेशस्कन्दजननि वेतरूपे धनेश्वरि विद्यांस धेहि मे कीर्तिं श्री अभिरामि नमोऽ सुदे सुवासिनि प्रिये मातः सौ माङ्गल्यविवर्धनि माङ्गल्यम् धेगिमे नित्यम् श्री अभिरामि नमोऽ सुदे महाभक्त सुब्रह्मण्य सुबोधिरे स्त्री राज राजेश्वरितम् देहि स्त्रि अभिरामि नमोऽ सुरे नित्यम् गुरुकल्याणीम् मम भोजागृहे शुभे बिम्बे दीपे धदा पुष्पे हरिद्रा कुङ्कुमे मम अभिराम्याहितम् सोऽस्त्रं यः पडे शक्ति सन्निधो यशो वचः मङ्गलम् न भवेन् सुगा विरामसुन्दर्यै नमः